नमस्कारः। अद्य वयं संस्कृतभाषायाः आङ्ग्लभाषायाम् अनुवादविधि इति विषयम् अधिकृत्य पठिष्यामः। अद्य पठनीया विषयाः सन्ति देवनागरीवर्णानां कति संख्या, कानि च तेषाम् उच्चारणस्थानानि इति एतेषां विषयाणां विषये अधिगमिष्यामः। तेषां भेदनिरूपणं करिष्यामः। देवनागरी लिपिं शुद्धरूपेण रोमन् लिप्यां कथं लिखिष्यामः इति विषयम् अधिकृत्य अपि चर्चां विधास्यामः। संस्कृत आङ्ग्लभाषयोः वाक्यरचनावैशिष्ट्यं किम् इति विषयम् अधिगमिष्यामः। संस्कृतशब्दानां वर्गनिरूपणं करिष्यामः। सुबन्तानां लिङ्ग वचन पुरुषाणां ज्ञानमपि करिष्यामः। सर्वनामपदानां चादयो अव्ययानां च वाक्ये प्रयोगविधिम् अधिगमिष्यामः। सम्प्रति संस्कृतभाषायाः परिचयः। देववाणी संस्कृतभाषा सर्वासु भाषासु प्राचीनतमा समृद्धतमा चास्ति। विशालं च अस्याः साहित्यम्। अस्यां भाषायां निहितं प्राच्य समस्तज्ञानं विश्वेस्मिन् सम्प्रेषणाय अद्यतनीय अन्ताराष्ट्रीय भाषा आङ्ग्लभाषायाम् अनुवादम् अपेक्षते। तदर्थं देवनागरी लिपिज्ञानम् अनिवार्यं, यस्यां संस्कृतभाषाया लिख्यते। संस्कृतवर्णान् लेखन रोमन् लिप्यां शुद्ध यथावत् लेखनं निर्दुष्टं न। यथा राम रमा अनयोः शब्दयोः, तवर्गः टवर्गयोः, णकार नकारयोः वा भेदं कथं स्यात्? राम RAMA RAMA, रमापि RAMA रामपि RAMA, तव TAVA अतः ट अतः ट टी, कष्टं KSHTAM, मूर्धन्य शकार तालव्य शकार दोनों SH द्वारा स्पष्टं क्रियते। एतदर्थं डायाक्रिटिकल चिह्नानां ज्ञानं नितराम् आवश्यकम्। रोमन् लिप्यां डायाक्रिटिकल चिह्नानां प्रयोगेण एव संस्कृतवर्णानां शुद्ध उच्चारणं लेखनं च कर्तुं शक्यते। अतः सम्प्रति देवनागरी लिपिः। देवनागरी लिप्यां वर्णसङ्ख्या 42 अस्ति। ते द्विधा स्वरा व्यञ्जनानि च। स्वरा 9 येषाम् अ इ उ रि ऋ एते आङ्ग्लभाषायां सिम्पल् वोवल् इति कथ्यन्ते। डिफ्थाङ्ग्स् संयुक्त स्वरा ए ऐ ओ औ एते आङ्ग्लभाषायां डिप्थाङ्ग् इति कथ्यन्ते। तदनन्तरं व्यञ्जनानि, तेषां संख्या अस्ति 33। स्पर्शा, अन्तस्था, ऊष्माण, सोनेट्। अत एव कुल वर्णसङ्ख्या 42 अस्ति देवनागरी लिप्याम्। अधुना अचां भेदा निरूपणं करिष्यामः। एते स्वरः उच्चारणकालस्य अपेक्षया ह्रस्व दीर्घ प्लुत संज्ञा स्यात्। स प्रत्येकम् उदात्त अनुदात्त स्वरित भेदेन त्रिधा। तालवादेषु सभागेषु स्थानेषु ऊर्ध्वभागे निष्पन्नो प्रत्येकम् अच् उदात्त संज्ञः स्यात्। तालवादिषु सभागेषु स्थानेषु अधोभागे निष्पन्नो स्वरः अनुदात्त संज्ञः स्यात्। उदात्त अनुदात्तत्वे वर्ण धर्मौ समाह्रियेते यत्र स स्वरः स्वरित संज्ञः स्यात्। परम् एते केवलं वैदिक संस्कृते एव प्रयुक्तम्। पुनरपि प्रत्येकम् अनुनासिक अननुनासिकत्वाभ्यां द्विधा। इत्थम् अचां भेदा अ इ उ रि एषां वर्णानां प्रत्येकम् 8 भेदा। ऋ वर्णस्य 12, तस्य दीर्घाभावात्। ए ओ ऐ औ वर्णानामपि 12, तेषां ह्रस्वाभावात्। अधुना
वर्णानाम् उच्चारणस्थानानि व्याख्यास्यामः। अकुह विसर्जनीयानां कंठ। अकार कवर्ग हकार विसर्जनीयानां स्थानमस्ति कंठ। यो अत्रे चित्रे एकेन प्रदर्शितम् अस्ति। इचुषाणां तालु। इकार चवर्गाणां यकार शकाराणां स्थानमस्ति तालु। ऋटुरसाणां मूर्धा। ऋकार टवर्ग रेफ शकाराणां स्थानमस्ति मूर्धा। मूर्धा तृतीयस्थाने प्रदर्शितमस्ति। ऋतुलसानां दन्ता। लिकार तवर्ग लकार सकाराणां स्थानमस्ति दन्तः। उपपद्मानीयानाम् ओष्ठौ। उकार पवर्ग उपद्मानीय एतेषां स्थानमस्ति ओष्ठौ। पफाभ्यां प्राग् अर्धविसर्ग सदृशः उपाद्मानीय स्यात्। यमङण नानानां नासिका च। उपर्युक्त कंठ तालु मूर्धा दंता ओष्ठौ आदि स्थानानि यमङण न कारस्य प्रदर्शितमस्ति। एतेषां नासिका अपि तेषां स्थानम् अस्ति। कंठ नासिका यकारस्य, तालु नासिका नकारस्य, मूर्धा नासिका णकारस्य, दन्ता नासिका नकारस्य स्थानमस्ति। एतेतयो कंठतालु ए ऐ संयुक्त स्वरः। एते अ अकारस्य इकारस्य योगेन ए भवति। अथ अस्य स्थानमस्ति कंठतालु। यतः अकारस्य स्थानं कंठः अस्ति, इकारस्य स्थानं तालु, अतः एकारस्य स्थानं कंठतालु वर्तते। ओ दोतौ कंठोष्ठम। ओ औ अपि संयुक्त स्वर। अतः अ उकारस्य योगेन ओ भवति। अकारस्य स्थानं कंठ, उकारस्य ओष्ठौ, अतः ओकारस्य स्थानमस्ति कंठोष्ठम। वकारस्य दन्तोष्ठम। एते दन्त एते ओष्ठम वकारस्य स्थानं। नासिका अनुस्वारस्य सम्प्रति वर्णानाम् उच्चारण प्रयत्न। यत्ने द्विधा आभ्यन्तरे बाह्यश्च। आभ्यन्तर प्रयत्न पंचधा विद्यते। स्पष्टं प्रयत्नं स्पर्शानां। स्पर्शानाम् अंतर्गते कादयो मावसान इति व्यंजना आपतन्ति। ईषत् स्पृष्टम् अन्तःस्थानाम्। अन्तःस्थानाम् अंतर्गते य र ल व इति व्यंजना आपतन्ति। ईषत् विवृत्तम् ऊष्मणाम्। ऊष्मणाम् अंतर्गते श श स इति वर्णा आपतन्ति। विवृत्तं स्वराणां। स्वराणां यत्नः विवृत्तमस्ति। ह्रस्वस्य अ वर्णस्य प्रयोगे संवृत्तं, प्रक्रिया दिशायां तु विवृत्तम् एव। अधुना वयं बाह्य यत्न भेद निरूपणं करिष्यामः। बाह्यास्तु बाह्यप्रयत्नाः सन्ति एकदश विधा। ते अत्र दर्शितं वर्तते। विवारा संवारा अघोषाश्च। एतदन्तर्गत वर्गस्य प्रथम द्वितीय वर्णा श श स ते यान्ति। क ख श च छ वर्णानां प्रथम क च ट त प, वर्गाणां द्वितीय ख छ ठ थ फ अश श स एते आपतन्ति। संवार नाद घोषाश्च हश हश अंतर्गत आपतन्ति। वर्गाणां तृतीय चतुर्थ पंचम य र ल व यणश्च ग ज द। अधुना बाह्य यत्न भेद निरूपणम्। बाह्य प्रयत्नास्तु एकादशथा। ते खर विवार श्वास अघोषाश्च। खर इति अंतर्गते वर्गाणां प्रथम वर्गाणां द्वितीय श श स इति वर्णा आपतन्ति। हश संवार नाद घोषाश्च। हश अंतर्गते वर्गाणां तृतीय चतुर्थ पंचम यणश्च य व र ल एतेषाम् आपतन्ति। अल्पप्राणः
वर्गाणां प्रथम तृतीय पंचमा यणश्च अल्प्राणा अंतर्गतम् आपतन्ति। महाप्राणः वर्गाणां द्वितीय चतुर्थ शलश्च। उदात्त अनुदात्त स्वरित इति अंतर्गते सर्वे एव स्वरा आपतन्ति। अ इ उ रील् रि ए ओ ऐ औ। अधुना वयं वर्णानां वर्गकरणम् उच्चारणस्थानानि रोमन् लिप्यां चिह्नानि च पठिष्यामः। अत्र स्पर्शा अन्तस्था ऊष्माण विसर्ग अनुस्वारः। स्पर्शा एतस्य अंतर्गते ग्रुप ऑफ क कु कवर्ग कवर्गस्य क ख ग घ ङ इति वर्ण आपतन्ति। रोमन् लिप्यां चिह्नानि पश्यतु। के क का ख के एच ख ग जी घ जी एच एंड ङ वर्णस्य हेतु न लिखित्वा उपरे बिंदु डायक्रिटिकल मार्क इति प्रयुज्यते। ते सन्ति कंठ्य। स्पर्शा नाम अंतर्गते कु चु वर्गस्य अंतर्गत च छ ज झ य आपतन्ति। डायक्रिट रोमन लिप्यां चिह्नानि च सी छ सी एच ज जे झ जे एच य न उपरि पंक्ति विद्यते। एतेषां स्थानम् अस्ति तालव्यः। ते पैलेटल्स इति उच्यन्ते। ग्रुप ऑफ ट टवर्ग ट ठ ड ढ ण। रोमन लिप्यां तेषां चिह्नम् अस्ति ट अधो बिंदु प्रयुज्यते। ठ अन्त टी एच ट ठ ड ढ ण। अत्र सर्वत्र वर्णानाम् अधो बिंदु प्रयुज्यते। ते सन्ति सेरिब्रल्स मूर्धन्य। ग्रुप ऑफ त तवर्ग त थ द ध न। अत्र रोमन लिप्यां टी टी एच डी डी एच न इति लिख्यते। ग्रुप ऑफ प प फ ब भ म। रोमन लिप्यां पी पी एच बी बी एच एम इति रूपेण लिख्यते। ते सन्ति लेबियल्स ओष्ठ्य। अंतस्था अत्र य व र ल। य वाई द्वारा व वी द्वारा र आर एल द्वारा ल इति वर्णस्य वर्ण लिख्यते। ऊष्माणः तालव्य श रोमन लिप्यां एस उपरि डॉट प्रयोगेन श मूर्धन्य श रोमन लिप्यां एस अधो डॉट बिंदु रूपेण स दन्त्य स रोमन लिप्यां एस इति चिह्नेन दृश्यते। ह एच विसर्ग अनुस्वार। इत्थं देवनागरी लिपेः रोमन लिप्यां चिह्नानि प्रयोगं कथम् इति ज्ञातम्। अधुना स्वराणां रोमन लिप्यां चिह्नानि। ह्रस्वस्वरा आंग्लभाषायां शॉर्ट वॉवल्स इति कथ्यन्ते। अ ए ई ऐ उ यु रि आर्। अन्तरं भेदं किं? र रि मध्ये र आर् द्वारा रि आ रेफस्य अधो बिंदु द्वारा प्रकटं भवति। लि एल् आर् आरस्य अधो बिंदु वर्तते। एते पंच ह्रस्वस्वरा। दीर्घस्वरा आंग्लभाषायां लॉन्ग वॉवल्स आ ई उ रि ए ऐ ओ औ। एते दीर्घस्वरा सन्ति। रोमन लिप्यां ए ऐ यू आर ए ऐ ओ ए यू। अ उपरि रेखा, ई उपरि रेखा द्वारा, यू उपरि रेखा द्वारा, रि उपरि रेखा द्वारा आ ई उ रि इति वर्णानां दीर्घरूपत्वं रोमन लिप्यां दृश्यते। प्लुत्स्वरा
प्लुत्स्वरा वैदिक संस्कृते एव प्रयुक्तम्। आ त्रिमात्रा द्वारा प्रकटितं भवति। आ इ उ रि लृ ए ऐ ओ औ। अत्र त्रि मात्रा द्वारा येषां प्लुत् रूपं प्रकटितं। स्वराणां रोमन् लिप्यां चिह्नानि। अतः वयं कथयितुं शक्नुमः यत् संस्कृतव्याकरणे देवनागरी लिप्याः वर्णानां भेदाप्रभेदाश्च उच्चारणस्थानानि च इत्येषां विवेचनं वैज्ञानिकदृष्ट्या कृतम् अस्ति। रोमन् लिप्यां डायक्रिटिकल चिह्नानां प्रयोगेण एव संस्कृतवर्णानां शुद्ध उच्चारणं लेखनं च कर्तुं शक्यते। अधुना संस्कृत आङ्ग्लभाषयोः वाक्यरचनावैशिष्ट्यं किम् इति ज्ञास्यामः। आङ्ग्लभाषायां पदानां सम्बन्धबोधनाय संज्ञा प्रत्यय विभक्ता सन्ति। यथा ऑफ राम और इन द हाउस। अत्र ऑफ राम एंड इन द हाउस च पृथक् पृथक् प्रयुक्ता भवन्ति। परं संस्कृतभाषायां पदानां मिथः सम्बन्ध बोधनार्थं विभिन्न सुप्रत्यया संज्ञासु प्रयोज्यन्ते। यथा राम प्रातिपदिकेन सह षष्ठी विभक्त्यर्थक ङस् प्रत्ययस्य योगेन निष्पन्नं पदं रामस्य। एवमेव गृहे ङसि प्रत्ययस्य योगेन निष्पन्न पदं गृहे संयुक्ता सन्ति। द्वितीय वैशिष्ट्य क्रियापदेषु आङ्ग्लभाषायां क्रियापदेषु क्रियाः प्रत्ययाश्च पृथक् पृथक् भवन्ति। यथा राम हैज़ गॉन अथवा हरि इज़ कमिंग। हैज़ गॉन पृथक् पृथक् भवन्ति, इज़ कमिंग पृथक् पृथक् भवन्ति। परन्तु संस्कृतभाषायां तिङ् प्रत्ययां योगेन निष्पन्नानि क्रियापदानि वाक्ये प्रयुज्यन्ते। यथा रामः अगच्छत्, हरि आगच्छति। अत्र अगच्छत् आगच्छति इति रूपे प्रकृति प्रत्यय मिलित्वा संयुक्तरूपेण प्रयुज्यन्ते। तृतीय भेद आङ्ग्लभाषायां वाक्ये पदानां क्रमम् अर्थज्ञापनाय महत्वपूर्णम्। यथा राम सौ हरि। अत्र राम कर्ता, हरि कर्म अस्ति। परं शब्दानां क्रम परिवर्तनेन अर्थ परिवर्तनम् अपि भवति। यथा हरि सौ राम। अत्र हरौ कर्तृत्वं रामे च कर्मत्वम् आपद्यते। कथं? क्रम परिवर्तनेन। परं संस्कृत भाषायां वाक्ये प्रयुक्ताः पदानां सुप्रत्ययाः एव वाक्यस्य अर्थ प्रतिपादयन्ति। ते क्रमं न अपेक्षन्ते। यथा रामः हरिम् अपश्यत्। अत्र रामः कर्ता, हरिं च कर्मः अस्ति। अतएव अनयोः प्रयुक्तौ सुप् अं च प्रत्ययौ तयोः कर्तृत्वं कर्मत्वं च दर्शयेते। अनयोः क्रम परिवर्तनेन अपि हरि रामः अपश्यत् वाक्यस्य अर्थ त एव भवति। अधुना संस्कृत शब्दानां वर्ग निरूपणं कथम्? संस्कृत शब्दः त्रिविधः: सुबन्तः, तिङन्तः, अव्यवः। संस्कृत शब्दानां वर्ग निरूपणं। सुबन्तः सुप् तिङन्तं पदं यदा संस्कृत प्रातिपदिकः विभिन्न विभक्त्यर्थकै सुप् प्रत्ययैः सह युज्यते तदा स पदसंज्ञः स्यात्। आङ्ग्लभाषायाः समं संस्कृतभाषायां त्रयः लिङ्गाः पुरुषाः च भवन्ति। लिङ्गः पुल्लिङ्गः मैस्कुलिन् इति आङ्ग्लभाषायां, स्त्रीलिङ्गः फेमिनैन्, नपुंसकलिङ्गः न्यूटर्। सर्वत्र संज्ञायाः लिङ्गस्य अनुसारेण पदस्य लिङ्गस्य न। आङ्ग्लभाषायाः समं संस्कृतभाषायां
त्रयः लिङ्गाः पुरुषाः च सन्ति। पुरुषः आङ्ग्लभाषायां प्रथम फर्स्ट पर्सन संस्कृतभाषायाम् उत्तमपुरुषः भवन्ति, तथा च थर्ड पर्सन प्रथमपुरुषः वर्तते। पुरुषः त्रिधा, यथा प्रथमपुरुषः, मध्यमपुरुषः, उत्तमपुरुषः च। वचनानि संस्कृतभाषायां त्रीणि वचनानि सन्ति, परम् आङ्ग्लभाषायां द्वे एव। संस्कृतवचनानि सन्ति एकवचनं, द्विवचनं, बहुवचनं च। वचनप्रयोगवैशिष्ट्यम् अधुना वयं पश्यामः। कुत्र कुत्र वचनवैचित्र्यं दृश्यते इति वयम् अत्र पश्यामः। सम्पूर्णजाते वर्गस्य वा बोधनाय एकवचनं बहुवचनं वा प्रयुज्यते। सम्मानार्थे बहुवचनम् अपि प्रयुज्यते, यथा ब्राह्मण पूज्यः अथवा ब्राह्मण पूज्यः। एकवचनेन समूह प्रतिपादनं भवति, यथा बुद्धिमत्सु नरः श्रेष्ठः। अत्र नरः समूह प्रतिपादनं करोति, अतः एकवचनेन प्रयोगः भवति नरः। आदरसूचनार्थं बहुवचनस्य प्रयोगं वर्तते, यथा महोदया, सर के लिए महोदया। महान्तजना स्वकीय हेतु कदाचित् उत्तमपुरुषे एकवचनस्य स्थाने बहुवचनस्य प्रयोगं कुर्वन्ति, यथा वयमपि भवत्यौ किमपि पृच्छामः, I too ask you something। अत्र एकवचन स्थाने बहुवचन वयम् इति प्रयुक्तं भवति। परं युग्मस्य अर्थे प्रयुक्तानि द्वय, द्वितीय, युगल, युग, द्वन्द्व इत्यादीनि पदानि एकवचने एव प्रयुज्यन्ते, यथा बाहुद्वयं, चरणयुगलं। द्विवचनान्तपदं समानवर्गस्य पुल्लिङ्ग स्त्रीलिङ्ग च प्रतिपादयति, यथा पितरौ, पेरेंट्स, पितरौ, माता च पिता च पितरौ। पदानि यथा हस्तौ, पादौ, नयने संस्कृतभाषायां द्विवचने एव प्रयुज्यन्ते, परम् आङ्ग्लभाषायाम् एते बहुवचने व्यवह्रियन्ते। स हस्तौ अप्रक्षालयत्, ही वॉश्ड हैंड्स। हस्तौ द्विवचन प्रयोग संस्कृतभाषायां, हैंड्स बहुवचने आङ्ग्लभाषायां। पदानि यथा दारः, गृहः इत्यादीनि बहुवचने एव प्रयुक्तानि सन्ति। कश्चिद्, एकः च पदे प्रायः निश्चितार्थे आङ्ग्लभाषाया ए सर्टन् प्रयुज्येते, यथा कश्चिद् नरः, एकः बालकः। सर्वनाम तद् पुल्लिङ्ग, स्त्रीलिङ्ग, नपुंसकलिङ्गे आङ्ग्लभाषाया द अर्थे भवति, यथा स नृपः, द किङ्ग्। संस्कृतभाषायां देशानाम् अभिधानं बहुवचने भवति, यथा भारतानां, यवनानां, मद्राणां। परम् एषु शब्देषु देशं, राष्ट्रं, नगरं, नगरी इत्यादिभिः पदैः योगेन युक्ते सति एकवचनं स्यात्, यथा भारतदेशं। देशं प्रयोगं न कृत्वा भारत एकवचने प्रयोगं भवति, देशं योजनेन भारतदेशम्, अन्यथा बहुवचने भारतानाम्। एतदृशं यवनदेशं, मद्रदेशं, न तु मद्राणाम् और यवनानां बहुवचने। देशं योगेन एकवचने प्रयोगं भवति, यवनदेशं, मद्रदेशम् इति। अधुना संस्कृतभाषाया पुरुषवचनानि च। संस्कृतभाषायां पुरुषः त्रयः, प्रथमपुरुष, मध्यमपुरुष, उत्तमपुरुष। आङ्ग्लभाषायां प्रथमपुरुषाय थर्ड पर्सन, मध्यमपुरुषाय सेकेंड पर्सन, उत्तमपुरुषाय फर्स्ट पर्सन इति अस्ति। वचनानि
त्रीणि संस्कृतभाषायाम्, आङ्ग्लभाषायां द्वे एव। संस्कृतभाषायाम् एकवचनं, द्विवचनं, बहुवचनं। कथं वर्गीकरणं स्यात् पश्यतु। प्रथमपुरुषे एकवचनं पुल्लिङ्गशब्दस्य, स द्विवचने तौ, बहुवचने ते। एवमेव स्त्रीलिङ्ग सर्वनाम्नि एकवचने सा, द्विवचने ते, बहुवचने तः। स तौ ते, सा ते, तः। नाम मध्यमपुरुषे एकवचने त्वं, यू, द्विवचने युवां, यू टू, बहुवचने यूयं, यू ऑल। उत्तमपुरुषे एकवचन रूपम् अस्ति अहम्, आई, द्विवचने आवां, वी टू, बहुवचने वयं, वी ऑल। अधुना संस्कृतभाषाया सर्वनामनिरूपणं करिष्यामः। संस्कृतभाषायां मध्यपुरुषस्य, उत्तमपुरुषस्य च सर्वनामनि अस्मद् च युष्मत् च लिङ्गम् अनपेक्षेते, परम् अन्यानि सर्वनामानि संज्ञां लिङ्गम् अपेक्षते। संस्कृतभाषायां भवत् प्रातिपदिकस्य प्रयोगम् आङ्ग्लभाषायाम् आदरसूचनार्थं मध्यमपुरुषाय भवति, परं क्रिया प्रथमपुरुषस्य अनुसारेण भवति। यथा भवान् आगच्छतु, यू मे कम्। यू मध्यमपुरुषस्य कर्ता अस्ति, परम् एतदर्थे प्रयुक्तं भवान् इति वर्तमाने सति क्रिया आगच्छतु प्रथमपुरुषस्य। आदरप्रदर्शनार्थं भवत् प्रातिपदिकस्य के समीपस्थे सति अत्र इति, दूरस्थे सति च तत्र इति उपसर्गं योज्यते। यथा अत्र भवान् रामः, द वेनरेबल राम। तत्र भवति सीता, द वेनरेबल सीता, हु इज नॉट नियर। तद् प्रसिद्धार्थे, वेल नोन, प्रायः प्रयुज्यते। यथा तान्येव वनस्थलानि, दोज वेल नोन फॉरेस्ट साइट्स। च and, to, but, he, for or because, वा और कदापि वाक्यारंभे न प्रयुज्यन्ते। च सह युक्तानां पदानाम् अन्ते च प्रयुज्यते, पदानां मध्ये न। यदि, चेत्, इफ, प्रायः विधिलिङ्ग लकारे प्रयुज्येते। तथा लाइकवाइज प्रायः च स्थाने प्रयुज्यते। यथा रामस्तथा रमेशः च, राम एंड रमेश। इदं सुबन्तानां चाटः। सुबन्त एकपद अनेकपद रूपेण द्विविध। यथा घटपट एकपद, घटरूपं कंपाउंड वर्ड अनेकपदः। एकपदः पुनः यौगिक रूढ़ भेदेन द्विधा। यौगिक धातु कृदंत मिलित्वा कृदंत शब्द अत्र नाम तद्धित प्रत्यय युक्तेन तद्धिता भवन्ति। एते सन्ति सुबन्तः। अधुना पाठस्य उपसंहारः करिष्यामः। अतः वयं कथयितुं शक्नुमः यत् संस्कृतव्याकरणे देवनागरीलिप्याः वर्णानां भेदा प्रभेदाश्च उच्चारणस्थानानि च इत्येषां विवेचनं वैज्ञानिकदृष्ट्या कृतम् अस्ति। रोमन लिप्यां डायक्रिटिकल चिह्नानां प्रयोगेण एव संस्कृतवर्णानां शुद्ध उच्चारणं लेखनं च कर्तुं शक्यते। व्यक्तिवाचक संज्ञानां स्थाने अनुच्छेदे क्वचित् तेषां सर्वनामानि प्रयुज्यन्ते। तेषां प्रयोगनियमान् अव्ययां च अत्र ज्ञातम्। छात्रः, अग्रे पाठे वयं तिङन्तानां भेदा प्रभेदाश्च प्रयोगा इति विषयम् अधिकृत्य पठिष्यामः। धन्यवादः।